हरिः ओम श्री गणेशाय नमः। भैरव कवचम्। ओम सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां वटको देवो भैरवः सर्वकर्मसु पूर्वश्यामशिताङ्गो मां दिशि रक्षतु सर्वदा। अग्नियेन च रुरुपातु दक्षिणे चण्डभैरवः नैऋत्यं क्रोधन पातु उन्मत्तः पातु पश्चिमे। वायव्यां मा कपाली च नित्यं पयत सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यान्तु सर्वदा। संहारः भैरवः पश्य दिशान्यं च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मातं सर्वतो देवसेवितः द्रव्यलो वनन्ते च वने घोरस्तथावतु। जले तत्पुरुषः पातु स्थले ईशान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकिनी पुत्रकः पातु दारास्तु लाकिनी सुतः। पातु सकीनिका पुत्रः सैन्यं वै कालभैरवः। मालिनी पुत्रकः पातु पशूनश्वान् ज्ञानस्तथा। महाकालोऽवतु श्रियं मे सर्वतो गिरा। वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। हरिः ओम श्री गणेशाय नमः। भैरव कवचम्। ओम सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां वटको देवो भैरवः सर्वकर्मसु पूर्वश्यामशिताङ्गो मां दिशि रक्षतु सर्वदा। अग्नियेन च रुरुपातु दक्षिणे चण्डभैरवः नैऋत्यं क्रोधन पातु उन्मत्तः पातु पश्चिमे। वायव्यां मा कपाली च नित्यं पयत सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यान्तु सर्वदा। संहारः भैरवः पश्य दिशान्यं च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मातं सर्वतो देवसेवितः द्रव्यलो वनन्ते च वने घोरस्तथावतु। जले तत्पुरुषः पातु स्थले ईशान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकिनी पुत्रकः पातु दारास्तु लाकिनी सुतः। पातु सकीनिका पुत्रः सैन्यं वै कालभैरवः। मालिनी पुत्रकः पातु पशूनश्वान् ज्ञानस्तथा। महाकालोऽवतु श्रियं मे सर्वतो गिरा। वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। भैरव कवचम्। ओम सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां वटको देवो भैरवः सर्वकर्मसु पूर्वश्यामशिताङ्गो मां दिशि रक्षतु सर्वदा। अग्नियेन च रुरुपातु दक्षिणे चण्डभैरवः नैऋत्यं क्रोधन पातु उन्मत्तः पातु पश्चिमे। वायव्यां मा कपाली च नित्यं पयत सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यान्तु सर्वदा। संहारः भैरवः पश्य दिशान्यं च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मातं सर्वतो देवसेवितः द्रव्यलो वनन्ते च वने घोरस्तथावतु। जले तत्पुरुषः पातु स्थले ईशान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकिनी पुत्रकः पातु दारास्तु लाकिनी सुतः। पातु सकीनिका पुत्रः सैन्यं वै कालभैरवः। मालिनी पुत्रकः पातु पशूनश्वान् ज्ञानस्तथा। महाकालोऽवतु श्रियं मे सर्वतो गिरा। वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। भैरव कवचम्। ओम सहस्रारे महाचक्रे कर्पूरधवले गुरुः
पातु मां वटको देवो भैरवः सर्वकर्मसु पूर्वस्यामशिताङ्गो मां दिशि रक्षतु सर्वदा अग्नियेन च रुरोपातु दक्षिणे चण्डभैरवः नैऋत्यं क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मा कपाली च नित्यं पयतु सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यान्तु सर्वदा संहारः भैरवः पश्य दिशान्यं च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मातं सर्वतो देवसेवितः द्रव्यलो वनन्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तु लाकिनी सुतः पातु सकीनिका पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशून्नस्वान् ज्ञानस्तथा महाकालो वतु श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रिय पातु भैरवो नित्यसम्पदा। हरिः ओम श्री गणेशाय नमः। भैरव कवचम्। ओम सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां वटको देवो भैरवः सर्वकर्मसु पूर्वस्यामशिताङ्गो मां दिशि रक्षतु सर्वदा अग्नियेन च रुरोपातु दक्षिणे चण्डभैरवः नैऋत्यं क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मा कपाली च नित्यं पयतु सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यान्तु सर्वदा संहारः भैरवः पश्य दिशान्यं च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मातं सर्वतो देवसेवितः द्रव्यलो वनन्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तु लाकिनी सुतः पातु सकीनिका पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशून्नस्वान् ज्ञानस्तथा महाकालो वतु श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रिय पातु भैरवो नित्यसम्पदा। भैरव कवचम्। ओम सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां वटको देवो भैरवः सर्वकर्मसु पूर्वस्यामशिताङ्गो मां दिशि रक्षतु सर्वदा अग्नियेन च रुरोपातु दक्षिणे चण्डभैरवः नैऋत्यं क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मा कपाली च नित्यं पयतु सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यान्तु सर्वदा संहारः भैरवः पश्य दिशान्यं च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मातं सर्वतो देवसेवितः द्रव्यलो वनन्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तु लाकिनी सुतः पातु सकीनिका पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशून्नस्वान् ज्ञानस्तथा महाकालो वतु श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रिय पातु भैरवो नित्यसम्पदा।